मणिमयमुकुलाढ्यामलङ्कृता कल्पजाली भवतु भुवनमाता सन्तति श्रीश्रीनः। ॐ हिरण्यवर्णां हरिणी सुवर्णं रजसदां चन्द्रां हिरण्यमयी लक्ष्मी जातवेदुम आवह तामा आवहं जातवेदो लक्ष्मीमनपगामिनीं यस्या हिरण्यं विन्देयं गामस्य पुरुषान्महम् अश्वपूर्वारथमध्यं हस्तिनाथप्रबोधिनीं श्रियं देवीमुभे सीमां देवी योगितां कांसोद्भुतां हिरण्यवरकारमाद्राजलन्ति तरतां तर्पयन्ति पद्मे सदां पदवर्णं तामहोपवै श्रियं मह मनसा काममहकौति वाचः सत्यमसीमहि पशूनारूपमन्यस्य महिषी श्रितान्यसः चन्द्रा प्रवासां यशसा जलन्ति श्रियं लोके देवदुष्टामुदानां तां पद्मिनीमी शरणं प्रपद्ये अलक्ष्मीरमेण सतातां वृणी। आदित्यवर्णो तपसो दिजातो वनस्पतिरथो वृक्षोत बिल्लो तस्य फलानि तपसा नदन्तो मायान्तराय स ब्रह्म अलक्ष्मीः। उपैतुमादिवसगा कीतश्च मणिना सह प्रादुर्भूतो सुराष्ट्रस्मिन् कीर्तिविद्यददातु मे। क्षुप्तपासामलां ज्येष्ठां मा लक्ष्मी नशाम्यहम् अभूर्ति समृद्धि च सर्वा निगुणमीगरा गन्धं द्वारादरा दर्शानितपुष्टां करीषिणी ईश्वरी सर्वभूतानां तामभ्योपवे श्रियं मह मनसा काममहकोति वाचः सत्यमसीमहि पशूनारूपमन्यस्य मयि श्री श्रियतान्यसः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियवासमी कुली मातरं पद्ममालिनी अपसृजन्तु सुखधनानि च गलितपसमे गृहे नित्यं देवी मातरं श्रियवासमे कुले आद्रां पुष्करणी पुष्टि पिङ्गलां पद्ममालिनी चन्द्रां हिरण्यमयी लक्ष्मी जातवेदुम आवहं तामा आवहं जातवेदु लक्ष्मीमनपगामिनीं यस्या हिरण्यं प्रबोधि गावो दास्युषां विन्देय पुरुषान्महं या सती प्रयतो भूत्वा जुहायादाय जन्मं सूक्तं पञ्चजर्चं च श्रीकामसततं जवेत्। महाभिषेकस्नानं।